एषा ते भिहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। एषा ते अभिहिता साङ्ख्ये बुद्धिः योगे तु इमां शृणु। बुद्ध्या युक्तः यया पार्थ कर्मबन्धं प्रहास्यसि। एषा ते भिहिता साङ्ख्ये। एषा ते विहिता साङ्ख्ये। बुद्धिर्योगे त्विमां शृणु। बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थ। बुद्ध्या युक्तो यया पार्थ। कर्मबन्धं प्रहास्यसि। कर्मबन्धं प्रहास्यसि। एषा ते भिहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु। एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। एषा ते भिहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्वमां शृणु। बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि।